श्रीवैद्यनाथात्वरीन्द्रं विश्ववन्द्यं सुमन्त्रं भजेऽहं यतीन्द्रं श्रीवैद्यनाथात्वरीन्द्रं बाल्ये कृतानेकयागं बिल्वपुष्पादिसम्पूजितानेकदेवं मोक्षाय सम्प्राप्तयोगं ध्यानयोगेन सन्त्यक्त सर्वार्थभोगं श्रीवैद्यनाथात्वरीन्द्रम् एकादशी प्राप्तन्यासं नन्दनाप्ते पुनर्द्वादशी त्यक्तदेहं नारायणेन्द्रात्तबोधं बोधितानेकसन्न्यासि विद्वत्समूहं श्रीवैद्यनाथात्वरीन्द्रं काषाय संवीतदेहं कालकालादिभक्त्या परित्यक्तमोहं शिष्यायुतायोक्तवेदं शान्तिदान्त्यादिसञ्चिन्न ब्रह्मात्मवेदं श्रीवैद्यनाथात्वरीन्द्रं भूषायिताक्षैकमालं भस्मलिप्तादिविस्तीर्ण सुत्तस्वपालं मन्त्रैः पराभूतकालं धर्मपालं सुलीलं सुचेलं दयालुं श्रीवैद्यनाथात्वरीन्द्रं कृत्रोगहारिन् नमस्ते हार्तमन्तः समस्तं तमस्त्वं हरासु श्रीराममन्त्रं जपन्तं कृष्णशास्त्र्यादिशिष्यौघसम्पूजिताङ्घ्रिं श्रीवैद्यनाथात्वरीन्द्रं नित्याग्निहोत्रैकदीक्षं पुत्रपौत्रादिसौभाग्यदानैकदक्षं संक्लिप्तदुर्वादिशिक्षं संश्रितानेकभक्तौकरक्षाकटाक्षं श्रीवैद्यनाथात्वरीन्द्रं रङ्गालये स्वप्नकाले रङ्गनाथेन गुर्वर्तमादर्शितं यं श्रीवाञ्छदेशे सुयज्ञे रामस्वावाक्यशास्त्री गुरुं तं प्रपेदे श्रीवैद्यनाथात्वरीन्द्रं श्रीस्वामी यज्वस्वनेत्रं स्वामिनाथात्वरीन्यस्तवेदादिशास्त्रं ज्योतिर्मयस्वीयगात्रं सुब्रह्मण्यात्वरीस्वान्तभक्तैकपात्रं श्रीवैद्यनाथात्वरीन्द्रं नित्यं समाधे समीपे दीक्षितानन्दरामस्य तातस्य योऽसौ ब्रह्मात्मभावं गतस्य तादपादस्य तातं समाधौ स्थितन्तं श्रीवैद्यनाथात्वरीन्द्रं स्तोत्रं कृतं भक्तिरम्यं पुत्रजानन्तरामेण सर्वार्थसिद्ध्यै भक्त्या पठन् भाग्यशाली सद्गुरोस्तु प्रसादात् भवेदेव सत्यं श्रीवैद्यनाथात्वरीन्द्रं विश्ववन्द्यं सुमन्त्रं भजेऽहं यतीन्द्रं श्रीवैद्यनाथात्वरीन्द्रं श्रीवैद्यनाथात्वरीन्द्रम्